एक एव अङ्कः, मातुर्वा पितुर्वा समान एव। तस्मात् तादृशः भग्नारम्भः हेरम्भः मम आरम्भं मम भाषणमेतत् स रक्षतु इति स्वपद्येन अहम् आरभे। कोऽयम् अश्रुतपूर्वः अज्ञातपूर्वः कश्चन अत्र अस्माकं मञ्चमधिरोहति इति यदि मतिरुत्पन्ना कस्यचित् तत् किञ्चित् उच्यते। अपरिचयादवज्ञा मा भूत् इति कारणात् किञ्चिदिव आत्मानमहं परिचाययामि। एषोऽहम् अस्यामेव नगर्यां जातः प्रवृद्धश्च आबाल्यादेव साहित्ये महतीम् आस्थां वहामि। बाल्ये तु प्रायशः आङ्ग्लसाहित्ये एव, परन्तु यावदहं प्रौढशालां गतः तावत् केनापि अनुकूलेन विधिना संस्कृतस्य स्पर्शः समजनि। तेन अहं तस्य रामणीयकेन चकित एव। तस्मादारभ्य उन्मत्त इव पिशाचेन गृहीत इव भूताविष्ट इव संस्कृतस्य अध्ययनम् अहम् आरब्धः। एवं युगपदेव यथा उदयनेन उक्तम्, अहं युगपदेव भारतीय विज्ञानसंस्थाने नाम IISc इति यद्वर्तते मल्लेश्वरे, तस्मिन् भौतिकीं विद्यां नाम फिजिक्स् अध्येतुम् आरब्धः। तत्र च पदवी प्राप्ता। तदनन्तरम् अहम् आक्स्फर्ड् विश्वविद्यालयं गतः, तत्र PhD पदवीं प्राप्तुं वर्षचतुष्टयात् अहम् अधीयानस्तत्रैव तिष्ठामि भौतशास्त्रं। परन्तु युगपदेव संस्कृतस्य अध्ययनं तु प्रचलत्येव। विशेषतस्तु तस्मिन् विश्वविद्यालये प्राचीनभारतस्य अध्ययनस्य कापि विशिष्टा परम्परा वर्तते। मोनियर् विलियम्स्, मैक्स् मुलर्, पुनः सर्वेपल्ली राधाकृष्णन्, BK मत्तिलाल्, थॉमस् बरो इत्यादयो विद्वांसः तत्र एव तस्थुः। तत्तु प्रसिद्धमेव। अपि च तत्र कश्चन विशालः ग्रन्थालयः, सर्वग्रन्थभूयिष्ठः, पुनश्च मातृकालयः, अपि च प्रायेण तत्र 20 PhD पदवीधारिणः संशोधकाः तिष्ठन्ति। भौतशास्त्रं वा प्राचीनगणितशास्त्रं, ज्योतिषशास्त्रं, न्यायः, वेदान्त, मीमांसा इत्यादयः प्रायेण सर्वेपि विषयाः तत्र अध्येतुं शक्यन्ते। तस्मादेव प्रायेण अद्यापि अक्षुण्णा एव गीर्वाणी मम कण्ठे तिष्ठति। तत्र संस्कृतेनापि कदाचित् अध्यापनं भवितुमर्हति। एवं तत्र गतेन मया अन्यासु प्राचीनासु भाषासु अपि रुचिर्प्रवृद्धा। अतः तत्र पाळिभाषा, प्राकृतभाषा, लैटिन् भाषा इत्यादि भाषाः अपि मया सम्पादिताः। अत्र यावदहं श्रीमता पाण्डुरङ्गिवर्येण आहूतः विदितवेदनं मा भूत् इति मया प्राकृतमुद्दिश्य किञ्चित् उच्यते इति उक्तं, तेन च अङ्गीकृतम्। अतः अद्य प्राकृते सुभाषितानि इति एतत् वस्तुगृहीतम्। किमर्थं सुभाषितं तर्हि अत्र तु प्रायेण प्राकृतस्य अध्ययनं न भवति। यदि दिङ्मात्रदर्शनं करणीयं तत्तु सुभाषितद्वारा एव युक्तं। यतोहि सुभाषितेन गीतेन युवतीनां च लीलया मनो न भिद्यते यस्य मुनिश्च अथवा पशुभिः। यतः सुभाषितेनैव प्राकृतस्य परिचयो भूत् इति मे मतिरुत्पन्ना, अस्मात् एतत् स्वीकृतं। परन्तु प्रथमं तावत् किम् एतत् प्राकृतं नाम इति उच्यते। प्रायेण नाम तु श्रुतं स्यात् सर्वैः, छाया अपि पठ्यते काव्येषु, परन्तु किं तत् इति तु स्पष्टतया न जानीयुः बहवः। तस्मात् किञ्चित् उच्यते। पुरा किल भारतवर्षे विशिष्य आर्यावर्ते संस्कृतप्राया कापि भाषा श्रूयते स्म लोकानां मुखात्। सा कालेन परिवर्तमाना बहुधा अभिद्यत। एवं बह्व्यः भाषाः जग्निरे, ते भाषाः प्राकृतानि न। तासु भाषासु या भाषाः साहित्यार्थं वाङ्मयरचनार्थम् उपयुक्ताः ता एव भाषाः प्राकृतमिति कथ्यन्ते। एतत्तु प्राकृतभाषायाः प्राचीनं लक्षणम्। अद्य तु प्राकृतं नाम पाळी अपि प्राकृतभाषा, पुनः अशोकन् प्राकृत्, गान्धारी प्राकृत् इति अभिधीयते। एतत्तु अर्वाचीनमेव। परन्तु प्राचीनलोके प्राकृतं नाम सा संस्कृतोद्भवा भाषा यया वाङ्मयं रच्यते, तत् प्राकृतमिति। परन्तु कथं श्रूयते इयं भाषा इति चेत्
एवं सुनिजै जोजनो सक्कहं आणै सोजनो पावुअंपि लीलायेच्छिया ओगमियुं सक्कै न संकणीयं पावुव भाषाऊ सुलभाच्य होयि एवं श्रूयते प्राकृतभाषा। तत्र संस्कृतात् महदन्तरं न विद्यते। प्रायेण श्रवणे तदन्तरमिव भाति, परन्तु लेखने तु तावदपि न दृश्यते, सुलभमेव। अन्तरं तु कन्नड ग्रान्थिकभाषा यथा कन्नडे वर्तते, पुनः मौखिकभाषा यथा वर्तते तथैव इल्ली एल्ला कडेयू इल्ली कत्तलागिदे, इल्ली कत्तलायितु तावदेव अन्तरम्। अत्र सर्वत्र अंधकारः प्रसृतः, सर्वत्र अंधारो पसर्यो तावदेव तत्र अन्तरं वर्तते। तर्हि किं निबद्धम् अनया भाषया इति चेत् तत्र बहवः कृतयः सन्ति। विशिष्य कापि मुकुटायमाना कृतिः नाम गाथा सप्तशती इति, गाः सप्तशती इति शृङ्गारकाव्यं। शृङ्गारकाव्ये आस्थं दधानो जनः यदि तत्काव्यं न पठति तस्य जीवितेनापि किम् इत्येव वक्तव्यं। तादृशी तस्य गुणवत्ता तत्र न शङ्कनीयं। सर्वैः आलङ्कारिकैः पूर्वसूरिभिः सा प्रशस्ता एव। एवं तद्विहाय बहवः कृतयः अन्येपि सन्ति, यथा सेतुबन्धः अथवा वसुदेवहिन्दी, तत् बृहत्कथायाः प्राकृतावतारः, एवं ततश्च कंसवधो रावणवधो। परम्परा तु अविच्छिन्ना एव प्रवर्तते। तदा तु यथा प्रथमं तु गाथासप्तशती विद्यते, तदनन्तरं राजशेखरेण लिखितं बहुभिः कविभिः लिखितम् अद्यापि नाटकेषु तु प्रयुज्यते एव। यथा जग्गुवकुलभूषणः अस्मदीय कर्णाटक एव, तेनापि नाटकेषु प्राकृतं प्रयुक्तमेव। तथा प्राकृतपरम्परा प्रसरति, परन्तु प्रायेण अद्य प्राकृतमिति न तावत् श्रूयते। परन्तु ते प्राकृते निबद्धानि सुभाषितानि तु अतीव रसमत्तमानि वर्तन्ते। तस्मात् तत्र किञ्चिदिव अद्य वयं मनो दधामः। अपि च एतदपि वक्तव्यं यद् एवं तु श्रूयते यत् प्राकृतं नाम विकृतं संस्कृतमिति, तथैव खलु भाति, अपशब्दाः एव तत्र भवन्ति। परन्तु तथा न चिन्तनीयं। परिवर्तनमेव भाषायाः सहजो कश्चन धर्मः। अतः भाषास्तु परिवर्तन्त एव सर्वदा, तत्र अन्यः कोऽपि विकल्पः एव नास्ति। अतः प्राकृते एव कश्चन स्वीयविशेषो गुणो वर्तते, तदस्माभिः गृहीतव्यं। तद् विकृतं संस्कृतमिति न मन्तव्यं। यदि कोऽपि विकृतं संस्कृतमिति मत्वा अधीते तस्य गुणं तेन न गृह्यते। पुनश्च संस्कृतं जानन् जनः प्राकृतं पठितुं शक्नोति इत्यपि तत्र निश्चयो न वर्तते। यतोहि प्राकृतभाषायाः स्वीया एव इडियम्स्, कोलोकेशन्स्, वचो विच्छित्तयः, पुनः फ्रेजस्, वेस् आफ् टेलिङ्ग् थिङ्ग्स्, वर्ड् फ्रीक्वेन्सीस् तथा भवन्ति। तदस्माभिः आदरणीयं, न तत्र अस्माभिः एतत्तु विकृतमेव संस्कृतमिति उपेक्षा न करणीया। अतः एषा भाषा तु स्वीया भाषा, सा तु अधीतव्या इति एवं मन्तव्यम्। तर्हि प्रथमं तावदहं मया चिन्तितं प्राकृतभाषायां तु प्रायेण 6 वा 7 वा सुभाषितसङ्ग्रहाः सन्ति। एते तु केचन तु संस्कृतसुभाषितसङ्ग्रहादपि प्राचीनतमाः भवन्ति। संस्कृते तु प्राचीनतमः सुभाषितसङ्ग्रहः विद्याकरस्य सुभाषितरत्नकोशः। तत्तु सर्वैः ज्ञातमेव। तदपि अतीव उत्कृष्टः कश्चन सङ्ग्रहः। तत्तु केवलं 11th सेञ्चुरीतः एव लभ्यते। तत्तु आश्चर्यकरं, विस्मापयति नितरां। यतोहि तस्मात् पूर्वं तु अस्माकं काव्यपरम्परा प्रवृद्धा एव। कालिदासः आसीत्, भवभूतिरभवत्, परन्तु बहवः कवयः आसन्। परन्तु सुभाषितसङ्ग्रहस्तु केवलं तस्मिन्नेव काले 11th सेञ्चुरी तदा एव लभ्यते, तत्पूर्वं तु न लभ्यते एव। परन्तु प्राकृतसङ्ग्रहाः लभ्यन्ते, नाम गाथासप्तशती लभ्यते, वज्रालङ्घं लभ्यते, तारागणः लभ्यते। अतः एतस्मात् संस्कृतादपि पूर्वं कथमासीत् मुक्तकपरम्परा भारतीयभाषासु इति एतस्मात् ज्ञायते। प्रथमं तु वयम् एतत् गाथासप्तशतीमेव स्वीकुर्मः। एतत्तु गाथासप्तशती नाम तत्र सप्तशती इति तु ज्ञायते एव, 700 पद्यानि तत्र सन्ति इति। सर्वमपि ग्रामजीवनस्य चित्रणं, नाम गोदावरी, महाराष्ट्रे नाम महाराष्ट्रे एव खलु गोदावरीनद्याः, पुनः तत्र नर्मदानद्याः तीरे स्थितेषु ग्रामेषु
किं घटितम् इति एव तत्र मुक्तकानि विद्यन्ते। परन्तु प्रत्येकमपि पद्यं तत्र प्रबन्धायमानमेव, तत्र अवश्यं पठनीयमेव सर्वैः। संस्कृतं जानन् जनः एतस्य पठनार्थमेव प्राकृतं पठेत्। एवम् एतदेव गाथासप्तशतीमेव अनुजीव्य संस्कृतशृङ्गारकाव्यपरम्परा जीवति। यथा तस्मिन्नेव बहूनि पद्यानि स्वीकृत्य, नाम चोरणं, प्लेजरिसम्, अर्थचोरणं यथा राजशेखरः वदति, तदेव स्वीकृत्य अमरुकेन स्वीयं अमरुशतकं रचितं। तत् साम्यं तु नितरां दरीदृश्यते एव। तद्भवतु नाम एवं तत्र ग्रामजीवनम् एतस्मात् लोके तु एवं प्रवादो दृश्यते। अपि च विद्वांसः अपि बहुत्र लिखन्ति ग्रन्थेषु यत् संस्कृतं तु द्विजातिभिर् उपयुज्यमानं किमपि किं कृत्रिमा भाषा कापि। तत्र तु कवयः केवलं किमपि चकोरचक्रवाकवडवानल इत्यादीन् चक्षुषाम् अगोचरान् विषयान् वर्णयन्ति, ते राजसद्मनि तिष्ठन्ति। परन्तु प्राकृतभाषा या वर्तते सा तु जनसामान्यस्य, पृथग्जनस्य, पामरस्य भाषा सर्वैरपि अवगम्यते स्म, न केवलं द्विजातिभिरिति। परन्तु एतत् तु नितराम् असत्यमेव। तत् कथमपि तैः स्वकपोलकल्पितं जल्पितमेव। यतोहि प्राकृतपरम्परा अपि प्रौढा परम्परा। तत् यावदहं पद्यानि उद्धरामि तावत् एतत् ज्ञायते, तदहं विस्तरेण कथयामि। परन्तु प्रथमम् इदानीं वयं पद्यानि एव शृण्मः, यतोहि तत् कालादिसमयादिनिर्णयेन तु न किमपि तस्मिन् न महान् गुणः। पद्यानि एव शृण्मः, भवन्तः गुणग्राहिणः एव गुणं गृह्णन्तु तत्र। एवम् अहं प्राकृतं पठामि, कदाचित् छायां वदामि, कदाचित् न वदामि, परन्तु भवतां श्रवणसंस्कारो भवतु कथं प्राकृतं श्रूयते इति। गाथासप्तशतीतः कानिचन पद्यानि इदानीं पठामि। गाहाणः गेहाणः तन्तीसद्धाणपोढमहिळानं ताणं स्वच्छीयदण्डो चेताणरसं न आणन्ति इति। पुनरपि वदामि। गाहाणः गेहाणः तन्तीसद्धाणपोढमहिळानं ताणं स्वच्छीयदण्डो चेताणरसं न आणन्ति। ಯಾರಿಗೆ ಗಾಹಾಣ ಗಾಥೆಗಳಲ್ಲಿ ಅಂದರೆ ಪ್ರಾಕೃತ ಪದ್ಯಗಳಲ್ಲಿ ಮತ್ತು ಹಾಡುಗಳಲ್ಲಿ ಮತ್ತು ವಾದ್ಯ ಸಂಗೀತದಲ್ಲಿ ಮತ್ತು ಸುಂದರಿಯರ ಲೀಲೆಗಳಲ್ಲಿ ಆಸಕ್ತಿ ಇರಲ್ವೋ, ಅವರು ರಾಸಿಕ್ಯ ಇರಲ್ವೋ, ಅವ್ರಿಗೆ ನಾವು ಏನು ದಂಡ ಕೊಡೋಣ ಅಂತ ರಸಿಕ ಸಮಾಜ ಕೇಳಿದ್ರೆ ಏನು ದಂಡ ಬೇಡ, ಅದೇ ಅವ್ರಿಗೆ ದಂಡ. ದಂಡ ಪುನರುಕ್ತ एव भवति इति गाथासप्तशती वदति। एवं तत्र प्रायेण शृङ्गारमयानि एव सर्वाणि पद्यानि। एवं कानिचन अहं कथयामि। धरिणीयमहाणसकं मलग्गमसिमलियेन हत्थेन चित्तं मुहं हसिज्जै चन्दावर्तङ्गहं पैना। काचन महिला, मम भार्या, महानसे नाम पाकगृहे स्थिता, तत्र अग्नेः पुरतः पाककार्ये मग्ना। तदा पतिरागत्य वदति, तस्याः मुखे नाम पाककार्येण तस्य मुखं किञ्चित् मसिमलिनितं, तत्र अग्नितः मसिमलिनितं भवति तस्याः मुखं। तदा पतिरागत्य वदति, इदानीं तव मुखं चन्द्रसादृश्यं भजते इति। यतोहि चन्द्रस्तु कलङ्कितः खलु, पूर्वं नासीत्, इदानीं तव मुखं चन्द्रसादृश्यं भजते इति। एवम् अन्यदपि, जस्सजहिंचिय पढमं तिस्सा अङ्गं निवडिया दिक्खि तस्सतहिंचेयठिया सद्वङ्गं केन विना दिग्धम्। काचन सुन्दरी पुनरपि तस्याः वर्णनं करोति रमणः, यत् तस्याः सर्वाङ्गं केनापि न दृष्टं, नाम तस्याः समस्तं सौन्दर्यं न केनापि दृष्टं, न कोऽपि कविः वर्णयितुमपि शक्नोति। किमर्थं? यतोहि प्रथमदर्शने यस्मिन् अङ्गे दृष्टिर्निपतति तस्मिन्नेव लग्ना भवति, न अन्यत्र नेतुमपि शक्यते। तस्मात् तस्याः सौन्दर्यस्य भागांशमेव ज्ञातुं शक्यते, न तु तत् समस्तम् इति कथयति। एवम् अन्या काचन महिला एवं प्रार्थनां करोति। अन्नमहिलापसङ्गं देदेव करेषु मध्यसुवरसा पुरुषा इक्कन्तरसा बहुदोषगुणे न जानन्ति न आनन्ति इति। सा कापि महिला एवं प्रार्थयते यत् हे ದೇವರೇ, ಹೇಗಾದರೂ ಮಾಡಿ ನನ್ನ ಗಂಡನಿಗೆ ಬೇರೆ ಹೆಂಗಸರ ಸಹವಾಸ ಮಾಡಿಸು ನೀನು ಅಂತ. ಯಾಕೆ ಅಂದರೆ
ಅವನು ಇನ್ಯಾವ ಹೆಂಗಸರನ್ನು ಅವ್ನು ನೋಡಿಲ್ಲ, ಅದಕ್ಕೆ ನಾನು ಎಷ್ಟು ಒಳ್ಳೆಯವಳು ಅಂತ ಅವನಿಗೆ ಗೊತ್ತಿಲ್ಲ इति सः कथयति। एवं तु मया चमत्कारीणि एव पद्यानि अत्र उद्धृतानि, यतोहि प्रायेण सभासद्भ्यः तदेव रोचते, परन्तु हृदयङ्गमानि अपि बहूनि पद्यानि तत्र विराजन्ते। अस्माकं काव्यपरा कदाचित् परावर्तिनि काले चमत्कारप्राया भवति रसपरम्परां हित्वा, परन्तु अस्मिन् तु रसभूयिष्ठानि पद्यानि एव अधिकानि। कदाचिदहं पठनसन्दर्भे अहं टिक् स्थापयामि, उत्कृष्टानि पद्यानि कानि इति विचेतुं। गाथासप्तशत्याः 100 पद्यानि पठित्वा पश्यामि, प्रायशः सर्वाणि अपि टिक् कृतानि एव, तथा तादृशी गुणवत्ता अस्य काव्यस्य। अन्यदेकं समसुखदुःखपरिवढ्यानकालेन रूढपेम्माणं निहुवाणमरैजं तं भुजियैयरं नुवं होयि इति। समसुख इत्यस्य छायां वदामि। समसुखदुःखपरिवर्धितानां कालेन रूढप्रेम्णां मिथुनयोः म्रियते यः तत् सः खलु जीवति इतरः मृतो भवति इति। नाम आजीवनं दम्पती भूत्वा तदनन्तरं यदि दम्पत्योः कश्चन एकः म्रियते, तदा यो मृतः स एव जीवितः, परन्तु यो जीवितः मरणं तु तस्यैव, एकान्ते एव स्थितः इति एवं तत्र पद्यम्। एवं तु अत्र कानिचन रसवन्तिपद्यानि उक्तानि मया। पुनः अहम् एकं शब्दालङ्कारभूयिष्ठं पद्यं कथयामि, यतोहि यथा मया पूर्वमेव उक्तम्, एवं भ्रान्तिर्भवति विदुषामपि यत् प्राकृतं नाम जनसामान्यस्य भाषा, सर्वैरपि गाथासप्तशी अवगम्यते स्म। अपि च केचनापि वदन्ति हलिको वा हलिकपुत्रो वा एतानि सर्वाणि पद्यानि अरिरचत् इति। तथा न। एतेषां पद्यानां रचयितारस्तु सर्वथा प्रौढाः कवयः, परम्परागताः, अलङ्कारेषु पुनः शास्त्रेषु निष्णाताः एव। अन्यथा तु एतादृशी, एषा तु परिष्कृता भाषा, एषापि संस्कृता भाषा, पामराणां भाषा एषा न। मम यत् ग्रन्थेषु विद्यते सा पामराणां न भाषा। अपि च एतदपि वक्तव्यं, राजशेखरस्य काले वा वेदान्तदेशिकस्य काले वा अथवा रामपाणिवादस्य काले वा प्राकृतं नासीदेव लोके। तत्तु संस्कृतवत् शिष्टैः रक्षिता ग्रन्थेषु निबध्यते स्म। कदाचित् पुरा प्रायेण लोके आसीत्, परन्तु यावत् कविभिर्रचिता तावत् तु तत् शिष्टैरेव प्रयुक्ता, लोके तु न तावदासीत्। एतत् शब्दालङ्कारभूषितं। पढमणिनीलमहुरमहुलोहिल्लालियुलबद्धझङ्कारम् अहिमहरकिरणनियुरं वचुम्बियं दलैकमलवलम् इति। पुनरपि कथयामि। पढमणिनीलमहुरमहुलोहिल्लालियुलबद्धझङ्कारम् अहिमहरकिरणनियुरं वचुम्बियं दलैकमलवनम् इति। अत्र यदि केवलं छाया पठ्यते तत्र महान् हानिरेव भवति, महती हानिरेव भवति तत्र। तस्मात् यदि केवलम् अर्थः अपेक्षितः, किञ्चित् संस्कृतछायया अपि तत् सिद्ध्यति, परन्तु यो काव्याध्ययने रसे आस्थां वहति तेन तु प्राकृतमेव पठितव्यं, न तु छायामाध्यमेन। किञ्चित् छायया तत्र शब्दालङ्कारस्तु लुप्यते। एवम् एषा तु गाथा सप्तशती इति काव्यम् इदानीं कृतं। एषा एव मुकुटायमाना कृतिः प्राकृते। तु एतद्विहाय अन्याः अपि सङ्ग्रहाः तु सन्ति एव। बप्पभट्टिः इति कश्चन, बप्पभट्टी इत्यपि स्यात् न जाने, इति कश्चन कविः, अपि च स तु जैनः आसीत्। प्रायेण प्राकृतपरम्परा तु जैनैरेव पालिता। बप्पभट्टी इति कश्चन कविः, तेन तारागण इति सुभाषितसङ्ग्रहः रचितः। तत्र 72 पद्यानि सन्ति, 172 पद्यानि सन्ति तस्मिन्। स तु प्रौढो कविः। तत्र शिष्टानि पद्यानि सभङ्गैः अभङ्गैः शेषैः नितरां दुर्बोधानि दृष्ट्या व्याख्या वर्तते, अन्यथा तु प्रायेण नावगम्यते एव। तत् प्राकृतस्य तु श्लेषे महती शक्तिर्वर्तते, यतोहि प्राकृते बहूनि अक्षराणि लुप्यन्ते। यतोहि उदाहरणं दास्यामि। यदा संस्कृते वयं प्राकृतं पदमेतत्
स्वीक्रियताम्। मः इति मः। संस्कृते मृग इति पदमपि प्राकृते मः इति भवति। मया इति शब्दमपि मृग इति भवति। मृत इति शब्दमपि मया इति भवति। अतः शब्दत्रितयं संस्कृते प्राकृते एकमेव अर्थं भजन्ते। तथैव एवमेव रण इति तत्तु रचना रदन रत्न इति त्रयं भवति। एवं तु प्राकृतशब्देषु अर्थबाहुल्यं भवति। तस्मात् श्लेषे तत्र महती शक्तिर्भवति। अत एव तत्र श्लेषे व्यापारः क्रियते कविभिः। अहं कवेर्कालं पुनः तस्य जीविकादि अद्य न कथयामि, यतोहि कालस्य इदानीम् अभावात्। साक्षात् पद्यानि एव पश्यामः। इदानीं श्लिष्टं पद्यम् अहं दर्शयामि, कथं प्राकृते श्लेषः क्रियते इति। नन्दौ सच्छन्दगति निर्मलपयपूरगार वमहग्गो जलनि पढिरुद्धपसरो सुकवीणसरस्सई पवहो। अत्र सरस्वत्याः स्तुतिः, नन्द तु सरस्वती प्रवाहः, नन्दौ सरसई पवहो। नन्द तु सरस्वती प्रवाहः। सरस्वती नाम नदी अपि भवितुमर्हति अथवा वाग्देवी अपि भवितुमर्हति। कीदृशो अयं सरस्वती प्रवाहः? सच्छन्दगयी, स्वच्छन्दगतिः। नदी तु स्वच्छन्दगतिरेव, यत्र इच्छति तत्र गच्छति। नदी तु स्वच्छन्दगतिः। पुनः वाग्देव्याः पक्षे सच्छन्दगतिः, छन्दसा सहिता गतिर् यस्याः सा तादृशी, तत् छन्दो सहिता गतिः वाग्देव्याः, छन्दस्सहिता गतिः। पुनः तस्याः निर्मलपपूरगारो महग्गो, निर्मलैः पदैः युक्ता का वाग्देवी, सरस्वती प्रवाहः, वाग्देव्याः प्रवाहः। अपि च नदीपक्षे तु निर्मलपयः, पा नाम पदम् अथवा पयः, उभयतापि भवति। निर्मलपयसा युक्ता नदी, सरस्वती नदी। एवं जलधिपरिरुद्धप्रसरो, जलधिप्रतिरुद्धप्रसरः नाम नद्यस्तु सागरे एव खलु अन्तं गच्छन्ति, तत् अतः जलधिप्रतिरुद्धप्रसरः सरस्वती नदी। अपि च जडधीः मूर्खैः प्रतिरुद्धप्रसरः, तदुच्यते खलु शिरसि मालिका इति। अरसिकेषु कवित्वनिवेदनं शिरसि मालिका इति तद्वदेव। जडधि सत्यं तदेव। जडधिजनैः मूर्खैः प्रतिरुद्धप्रसरः वाग्देवी इति। एवं तादृशी सरस्वती अस्मान् पातु इति। एवं तत्र अभङ्गश्लेषः, तत्र प्रत्येकपदस्य अर्थद्वयं भवति। अतः तत्र पदानि न भङ्क्तव्यानि भवन्ति। एवमेव अन्यदपि कथयामि अभङ्गश्लेषेण। वाणं पुरन्तरणं राहं जहनं सुवर्णमङ्गं ते सञ्चारिमासि सुन्दरि मन्मथभण्डारमञ्जूषा इति। कस्मैचित् सुन्दर्यै कथ्यते। एतत्तु प्राचीन पिकअप् लैन्स् इत्येव वक्तव्यं। भवती ये सुन्दरी, त्वं तु जङ्गमा मन्मथभण्डारमञ्जूषा वर्तते, नाम रत्नकोशं। भवती तु त्वं तु मन्मथस्य जङ्गमा कापि रत्नकोशः इव। तस्मात् वहनं स्फुरन्तरणं, भवत्याः वदनं स्फुरन्तरणं, स्फुरन्तरदनम् अथवा रत्नं। स्फुरन्तरणं, स्फुरन्तरत्नम् अथवा स्फुरन्तरदनं, वदनं स्फुरन्तरदनम् अथवा स्फुरन्तरत्नम्। एवं राहं जहनं, रजतं जघनम् अथवा रतदं जघनं, सुरतदं जघनं। सुवर्णमङ्गं ते, एतत्तु स्फुटं ज्ञायते। सुवर्णमङ्गं ते, अस्मात् रजतं वर्तते, सुवर्णं वर्तते, पुनः रत्नमपि वर्तते। भवती तु मन्मथ भण्डारमञ्जूषा वर्तते इति एवं प्रेयस्यै कथ्यते। एतत्तु अभङ्गश्लेषः। सभङ्गश्लेषोऽपि भवति। एतत्तु नितरां दुर्बोध एव, न ज्ञायते एव, तत्र व्याख्यानम् अपेक्षितम्। अत एव बहुधा तत्र बहवः प्राकृतगाथाः वदन्ति यत्
केवलं प्राकृतगाथाः तु विदग्धैरेव ज्ञायन्ते इति तत्र सर्वैरपि न ज्ञायते पामराणां तु न एव तत्र विदग्धेन भाव्यं जनेन कथ्यते किं पावकौभं पढियुं गुम्फेयुं ताज कुज्ज पशूनं कुवियं च पसाहेयुं अज्जविभावेन आनन्ति इति प्राकृतकाव्यं पठितुं गुम्फयितुं तथा च कुब्जकप्रसूनं कुपितां च प्रसादयितुम् अद्यापि बहवः न जानन्ति नाम दुष्करं किं दुष्करं लोके त्रयं दुष्करमिति कविर्वदति प्रथमं तु प्राकृतपद्यं पठितुम् एतादृशाः ये गूढार्थाः निगूढार्थाः गाथाः भवन्ति तान् अवगन्तुं दुष्करं पुनः कुब्जकप्रसूनं गुम्फयितुं तत् किं कुब्जकप्रसूनम् अहं न जाने प्रायः तु तत्र कण्टकानि भवन्ति इति मन्ये पुनश्च कुपितां प्रेयसीं प्रसादयितुं तदपि दुष्करम् एतत्त्रयं लोके दुष्करं द्वित्रा एव केचन जानन्ति न सर्वे इति एवं व्याख्यां विना तु अस्य अवगमनं दुष्करम् अपि च अस्माभिः कार्यं न कृतम् अस्मिन् वयं तु सर्वे सर्वदा वेदान्तमीमांसा व्याकरण इत्यादिषु एव मग्नाः महतीं भारतीयपरम्परां तत्तु विस्मरामः एव प्राक् संस्कृतं विहाय अन्यदपि वर्तते एतत् एवं बप्पभट्टेः तारागण इति काव्यं तदपि अवश्यं पठनीयमेव सर्वैः अपि च इदानीं वयं वज्जालग्गम् इति यद् वर्तते तत्र गच्छामः एतत् अपि प्रसिद्धमेव ज्ञायते सर्वैः एतत् जावल्लभः इति कश्चन कविः अकरोत् जैनः सोऽपि प्राकृते तु तस्य नाम जावल्लः इति परन्तु तत् किं जयवल्लभः इति वा जगद्वल्लभः इति वा तत्तु न ज्ञायते रत्नाकर इति व्याख्याता वर्तते स तु न तावन् निष्णातः परन्तु उपकारी एव भवति स तु जयवल्लभः इति कथयति एवम् अस्मिन् तु यथा संस्कृतसङ्ग्रहेषु भागाः भवन्ति यथा सज्जननिन्दा सज्जनप्रशंसा दुर्जननिन्दा प्रहेलिका पुनः जरा ऋतुवर्णनं शृङ्गारकाव्यं तथा बहवः भागाः भवन्ति व्रज्याः इति कथ्यन्ते वज्जालग्नं नाम व्रज्यालग्नम् इति विदुषामपि तस्य नाम किम् इति अद्यापि न स्फुटं भवतु नाम अत्र एवं पद्यानि सन्ति तत् प्रायेण तत्र स्थितानि पद्यानि बहूनि अस्य कालस्य नोपपद्यन्ते तस्मात् तस्य अश्लीलत्वात् नोपपद्यन्ते तानि तु अहम् अत्र न उद्धरामि परन्तु अन्यानि तु रसवन्ती तु अहम् उद्धरामि इदानीम् एतत् पुनरपि शृङ्गारमेव प्रायेण प्रकृते तु शृङ्गारभूयिष्ठता वर्तते एतत् तु कश्चन स्त्री पुरुषाय कथयति नाम रमणाय कथयति यत् परपुरप्रवेशविज्ञानलाघवं सुहसिक्कितं कथा येन पवित्रो ह्यये पडमं चियदंसणे मज्जा इति परपुरप्रवेशविज्ञानलाघवं सुभग शिक्षितं पुत्रा येन प्रविष्टो हृदये प्रथममेव दर्शने मध्या मम इति एतदपि पिकअप् लैन् एव वर्तते यत् परपुरप्रवेशविज्ञानम् एषा कापि सिद्धिर्वर्तते परपुरप्रवेशः सिद्धिः नाम एतस्मात् कन्नडभाषायां किं तत् परकायप्रवेश इति उच्यते तदेव परपुरप्रवेशः इति संस्कृते कथ्यते विशेषः जैनैः कथ्यते तत् परकायप्रवेशे कथं त्वया लाघवं लब्धः नाम भवान् तस्मिन् कथं निष्णातः सञ्जातः यतोहि अहं भवन्तम् एकवारमेव दृष्टवती सद्य एव मम हृदयं भवान् प्रविष्टः कथं भवता किं परकायप्रवेशः अधीतः वा इति सा पृच्छति एतत् कश्चन पुरुषः रमण्यै कथयति रत्तं रत्तेहि सितं सितेहि कसिनं कुनन्ति कसिनेहिं सियकसिनच्छीयत ए महच्चिरत्तो जनो चोज्जम् एतत् तु लोके सर्वथा प्रसिद्धं यदि वयं कुत्रचित् रक्तवर्णम् इच्छामः तत्र रेड् पेण्ट् वा रक्तवर्णं वर्णीयमेव वस्तु तत्र स्थापयामः खलु यदि कृष्णवर्णीयं वस्तु स्थापयामः तद् रक्तवर्णं न भवति अतः रक्तवर्णेन वस्तुना रक्तवर्णत्वं भवति अन्यस्य कस्यचित् एवं कृष्णवर्णेन कृष्णवर्णत्वम् अथवा सितवर्णेन सितवर्णत्वं भवति
परन्तु विचित्रमेतत् यत् भवत्याः दृष्टिः सित असितवर्णी वर्णं वहति भवत्याः दृष्टिः, परन्तु अहं तु रक्तो जातः, अहं सानुरागो जातः, मम रक्तवर्णत्वं कथम् एतत् प्रपन्नम् इति सः चमत्कारेण पद्यं कथयति कविः। एवं तु प्राकृतकाव्यानि यैः घटितानि तैरेव संस्कृतकाव्यानि अपि घटितानि। प्राकृतस्य पृथक् परम्परा, संस्कृतस्य पृथक् परम्परा इति तु नासीत्, प्रायेण पूर्वम् आसीत् कदाचित्, परन्तु 5th सेञ्चुरी तदूर्ध्वं तु तथा तु नाभवत्। अतः प्राकृतकाव्येषु प्राकृतपरम्परा, प्राकृतप्रशंसापद्यानि विद्यन्ते, कानिचन संस्कृतदूषितकानि अपि विद्यन्ते, तत्तु अन्यत्र कुत्रापि प्रायेण न लभ्यते। संस्कृते तु संस्कृतस्य प्रशंसा अपि न तावत् विद्यते, यतोहि संस्कृतमेव सर्वस्वं तत्र, अतः स्वप्रशंसा किमर्थं करणीया इति न क्रियते। प्राकृते स्वप्रशंसा क्रियते, यतोहि तत्र संस्कृतमपि स्थितं खलु, अतः स्वप्रशंसा करणीया इति क्रियते। अत्र कानिचन कथयामि। एतत् दज्झौ सक्क अकव्वं च निम्मीयं येन ಸಂಸ್ಕೃತಕಾವ್ಯ ಹಾಳಾಗಿ ಕಾವ್ಯ ಯಾರು ಬರೆದ್ರು ಅವರು ಹಾಳಾಗಿ ದಹ್ಯತು ಸಂಸ್ಕೃತ ಕಾವ್ಯಂ ದಹತು ಸಂಸ್ಕೃತಕಾವ್ಯಂ ಚ ನಿರ್ಮಿತಂ येन ಉಭಾವಪಿ ದಹತಾಂ इति कथयति। कुतः वंशहरण्यपलित्ते तडयट्टनतट्टनं पुनयि। यदि वंशगृहं बिद्रू ಬೆಂಕಿಗೆ ಹಾಕಿದಾಗ ಚಟಪಟ ಅಂತ ಹೇಗೆ ಶಬ್ದ ಬರುತ್ತೋ ಸಂಸ್ಕೃತ ಆ ರೀತಿ ಕರ್ಕಶ ಶಬ್ದ ಮಾಡುತ್ತೆ ಅಂತ, ಅದರಿಂದ ದಹ್ಯತು ದಹತಾಂ ಸಂಸ್ಕೃತಂ ಇತಿ ಸಂಸ್ಕೃತಂ ಚ ಸಂಸ್ಕೃತಂ ಸಂಸ್ಕೃತಂ येन ಅಂತ कथितम्। एवं च प्राकृतं यदि सभायां कथ्यते उत्तरं प्राकृतेनैव दातव्यम् इति, संस्कृतेन न दातव्यं। मृद्वी भाषा प्राकृतं, तस्य उत्तरमपि मृद्व्या एव गिरा भवेत्, न तु कर्कशेन संस्कृतेन इति। अतः कश्चन वदति पाय्यकव्युल्लापे परिवहनं सक्करेण जोदेयि प्राकृतकाव्योल्लापे प्रतिवचनं संस्कृतेन यो ददाति सो कुसुमसत्थरं पत्थरेण अबुः विनाशेयि। सः कुसुमस्रस्तरं प्रस्तरेण अबुधः विनाशयति। नाम ಅವನು ಹೂವಿನ ಹಾಸಿಗೆ ಮೇಲೆ ಕಲ್ಲು ಹಾಕಿ ಹೊಡೆದಂಗೆ ಆಗುತ್ತೆ ಸಂಸ್ಕೃತದಲ್ಲಿ ಮಾತಾಡಿದ್ರೆ ಪ್ರಾಕೃತದಲ್ಲಿ ಪದ್ಯ ಹೇಳಿದಾಗ। ಸಂಸ್ಕೃತೆ ಪ್ರಾಕೃತಸ್ಯ ನಿಂदा वर्तते वा संस्कृते कोऽपि तादृशम् अकार्यं कोऽपि न करोति सत्यम्। एवम् अपि च अन्यदेकं कथयामि। एतत् स्वामिनः विषये प्रायेण एतत्तु अस्माकं लोके सर्वत्र तु दरीदृश्यते एव इति। हिट् जडनिवहं तः च सुपत्तानि उत्तमङ्गेषु जह वहदितरू तः जहि बहूविता किन्न पज्यत्तम्। हिट्ठट्टे एतत्तु अधः अधः इति। हिट्ठट्टे केळगे, हिट्ठं नाम प्राकृते अधः इति, हिट्ठट्टे ಅಂದರೆ केळगे अधः अधो अधः इति। अधः तरुः जडनिकरं वहति। जडनिकरं नाम रूट्स्, जडं रूट्स् इति प्राकृते। अतः यत् रूट्स् भवति तत्तु अधः एव वहति, तत् जडनिकरम् अथवा मूर्खम् अधः वहति। पुनः सुपत्तानि सुपत्राणि अपि च पत्राणि यानि भवन्ति तानि तु तत् शिरसा एव धरति तरु। यदि अस्माकं प्रभवः नाम स्वामिनः अपि तथा आसन्, नाम जडान् पादे पुनः उत्तमान् जनान् शिरसा धरन्ति स्म, तत्तु उत्तमं भवति, परन्तु तथा न कुर्वन्ति स्वामिनः, जडानेव शिरसा धरन्ति। अपि च विद्वांसः विदुषःस्तु अधः एव भवन्ति इति कथयति। एतदपि किञ्चित् अहं वक्तुमिच्छामि इदानीं यत् छन्दसः विषये। यतोहि संस्कृतपरम्परा तु अविच्छिन्ना प्रवर्तते एव, परन्तु प्रायेण प्राकृतपरम्परा तथा अविच्छिन्ना न वर्तते। कश्चित् जनः उद्भवति यः प्राकृतं काव्यं रचयति, वेदान्तदेशिकः तमिळ्नाडु मध्ये अच्युताष्टकम् इति रचति। एवम् अन्यत्र कुत्र जग्गुवकुलभूषणः अत्र कर्णाटके स्वीयेषु नाटकेषु प्राकृतं प्रयुङ्क्ते स्म। एवम् अत्र कुत्रापि
जनाः स्वयमेव प्राकृतम् अधीत्य काव्यानि रचयन्ति, परन्तु परम्परा न वर्तते तादृशी। तस्मात् बहवः विषयाः लुप्यन्ते, न ज्ञायन्ते, अस्माभिरपि तत्र अवधानं न दीयते। एवं छन्दसि कश्चन मुख्यो अंशः लुप्तः। इदानीं जर्मनी देशे वेबर् इति कश्चन विदुषा तत् आविष्कृतम्। इदानीं तु न तत्तु प्रायेण 50 वर्षात् पूर्वमेव दिवङ्गतः वेबर् इति। तेनैव गाथासप्तशत्याः क्रिटिकल् एडिशन् अपि निर्मितं। तेन एतद् आविष्कृतं यत् एतत्तु सर्वाः अपि गाथाः खलु, नाम आर्याछन्दसि निबद्धाः। एतत्तु सर्वैरपि ज्ञायते यत् तस्मिन् षष्ठः गणः यः वर्तते सः जगणः इति। नाम लघु गुरु लघु ननान इति तत्र भवति। तत् उदाहरणाय परपुरप्रवेशभिन्ना नलावधं सुवः अत्र एतत् नयुक्तं। पाय्यकव्वुल्लापे पडिवनं सक्क एन जोदेहि, सक्क एन तत्र श्रूयते तत् जगणः। तत् सर्वस्मिन्नपि पद्ये भवति एव। परन्तु प्राकृते कश्चन विशेषांशो वर्तते यत् अस्माकं छन्दशास्त्रग्रन्थेषु अपि न विद्यते, प्रायेण कदाचित् तद् विस्मृतमेव। यत् यदि छन्दः आर्या विपुला भवति, विपुला नाम तत्र किं यतिभङ्गो भवति, तत् यतिभङ्गः तद् दोषाय न, तत् साधु एव मन्यते, नाम विपुलत्वं छन्दसः। तदा चतुर्थेन गणेन अपि जगणेन भाव्यम् इति नियमः। एतत्तु गाथासप्तशत्याम् अथवा एतासु सर्वेषु सङ्ग्रहेषु एतद् दरीदृश्यते एव, तत् नियमः अस्ति। परन्तु कथञ्चित् अस्माभिः तद् विस्मृतं, छन्दशास्त्रग्रन्थेषु अपि न विद्यते। तत्तु इदानीं वेबर् पण्डितेन तत् पुनरपि आविष्कृतम्। एवं बहवः अंशाः भवन्ति प्राकृते ये अस्माभिः विस्मृताः, तत् पुनरपि कथञ्चित् गवेषणीयाः, तत्र अस्माभिः प्रयत्नः करणीयः। मात्राछन्दसः छन्दसि श्लोकाः विद्यन्ते वा? मात्राछन्दसि मात्रागणनाधारेण एताः सर्वाः गाथाः तु मात्राछन्दसि एव निबद्धाः। तत्र च यदि लोपः भवति चेत् अक्षरस्य लोपः भवति तदा तत्र मात्रागणना कथं भवति? लोपः वा? नाम तत्र हाफ् उच्चारः भवति खलु, अर्धोच्चारः भवति खलु प्राकृते। वर्णानाम् अर्धोच्चारः इति न भवति, स्फुटमेव उच्चारः भवति, परन्तु तत्र व्यञ्जनानि रूप्यन्ते, वर्णाः। तत् कथयामि अहं। नाम इदानीं प्राकृते तत्र नियमः, निश्चिताः नियमाः भवन्ति। ककारः लुप्यते, गकारः पादमध्ये एव लुप्यन्ते, आदौ न लुप्यन्ते। ककारः लुप्यते, गकारः लुप्यते, चकारः लुप्यते, एवं नियमाः भवन्ति। पुनश्च महाप्राणाक्षराणि अपि लुप्यन्ते, नाम हकारत्वं प्राप्नुवन्ति इति तत्र नियमाः भवन्ति। संस्कृतस्य भिन्नः नियमः, प्राकृतस्य भिन्नः नियमः इति वर्तते इति वक्तव्यं। समानमेव छन्दसि समानम्, उच्चारणार्थं भिन्नो नियमः। छन्दसि तु नियमाः समानाः एव, तत्र भेदः न वर्तते। एवम् एतत् यद्मया उक्तम्, एतत् वर्जालग्गम् इति। तत्रापि 1000 पद्यानि सन्ति। प्रायशः आहत्य कति प्राकृते कति मुक्तकानि सन्ति इति चेत् अहं मन्ये 5000 स्युः प्रायेण। यतोहि एतानि सर्वाः गाथाः, नाम वर्जालग्गे, पुनः गाथासप्तशत्यां, पुनः छप्पण्णयगाहाकोशे, पुनः तारागणे आहत्य तत्र एव 3000 भवन्ति। पुनः अस्माकम् अलङ्कारशास्त्रग्रन्थेषु भूयसा उद्धरन्ति आलङ्कारिकाः। भोजस्य शृङ्गारप्रकाशे, पुनः सरस्वतीकण्ठाभरणे तत्र एव 2000 तत्र गाथाः वर्तन्ते। अतः सर्वाणि, अपि च जैनग्रन्थेषु यथा लीलावयी, तत्तु काव्यानि एव, लीलावयी, समरादित्यकथा अथवा प्रभावकचरिता, तादृशेषु अपि तत्र मुक्तकानि अत्र तत्र भवन्ति एव, प्रहेलिका अपि तत्र बहवः भवन्ति। एवं सर्वाः अपि सङ्गृह्य 5000 वा 6000 वा तु भवति एव। तस्मात् रुचिमत्तमानि पद्यानि सङ्गृह्य अस्माभिः
नूतनसङ्ग्रहः कश्चन करणीयः, यथा सुभाषितरत्नभाण्डागारः, तत्तु अद्यावधि न कृतम्। एस्.टी. भयानी इति यः अभवत् विद्वद्दिग्गजः, तेनैव सर्वमपि प्रायेण प्राकृतप्रपञ्चे कार्यं कृतं गते शतमाने। तेन किञ्चित् मुक्तकाञ्जलिः इति कश्चन लघुग्रन्थः निर्मितः, परन्तु तद् लघु एव, अस्माभिः तु करणीयः भवति। इदानीं चप्पण्णयगाः कोसो इति कश्चन ग्रन्थः, एषः ग्रन्थः चप्पण्णः इति कविना रचितम् इति। वस्तुतस्तु न कविः, कवयः इति वक्तव्यं, यतोहि एकेन कविना न रचितं। षट्प्रज्ञकाः इति कश्चन कविसमूहः अभवत् इति ज्ञायते। षट्प्रज्ञकानां नाम तु दण्डी, पुनः अभिनवगुप्तः, पुनः आनन्दवर्धनः, बहवः अन्येपि उद्धरन्ति। वी राघवन् ऋजुषा षट्प्राज्ञक इति कश्चन शोधप्रबन्धः एव लिखितः, तत् पठितुम् अर्हन्ति भवन्तः, अधिकं न कथयामि। एते विदग्धाः इति, विदग्धः कविसमाजः, ते पद्यानि रचयन्ति स्म, आशु एव रचयन्ति स्म, छेकाः ते, नाम श्लिष्टं काव्यमपि रचयन्ति स्म एवं। परन्तु कालक्रमेण अस्य षट्प्रज्ञक इत्यस्य पदस्य अर्थः एव कथञ्चित् परिवर्तितः। अतः अस्माकं कोशेषु तु षट्प्रज्ञको नाम विटः इति अर्थः ज्ञायते, नाम प्रथमस्तु विदग्धः इति अर्थः, परन्तु कालक्रमेण कथञ्चित् विटः इति अर्थः सञ्जज्ञे भवतु नाम। परन्तु तैः कविभिः एतत् प्रायेण बहवः कोशाः रचिताः, तेषु कश्चन एकः कोशः लभ्यते। अहं कानिचन पद्यानि उद्धराणि, यद्यपि विदग्धाः एकवयः, अस्मिन् कोशे तु वैदग्धी न दृश्यते एव। सर्वेपि पद्यानि ऋजुना एव पथा गच्छन्ति, तत्र भङ्गीभैतिः वक्रोक्तिः नास्ति, परन्तु कानिचन अहम् उद्धरामि। तम्नत्थि नरिन्दहरं सअलेमहि मण्डलेभमन्ताणं जत्थ अकारणकुर्या दोत्तिन्नि फलान वीसन्ति। एतत्तु सर्वेषाम् अनुभवगतमेव भवति। यत् कथयति, जगತ್ತಲ್ಲೇ ಗೌರ್ಮೆಂಟ್ ಆಫೀಸ್ ಇಲ್ಲ, ಎಲ್ಲಿಗೆ ನಾವು ಹೋದರೆ ಅಕಾರಣವಾಗಿ ಕೋಪ ಮಾಡಿಕೊಂಡು ನಮಗೆ ಕಷ್ಟ ಕೊಡೋ ಒಬ್ಬರೋ ಇಬ್ಬರೋ ಕಲರು ಅಫಿಷಿಯಲ್ಸ್ ಇಲ್ಲ ಅಂತ. ಗೌರ್ಮೆಂಟ್ ಆಫೀಸ್ ಅಂದರೆ ನರೇಂದ್ರ ಗೃಹಂ ಅಂತ ಹೇಳಿ ನಾನು. ತದ್ ನಾಸ್ತಿ ನರೇಂದ್ರ ಗೃಹಂ ಸಕಲೆ ಮಹಿಮಂಡಲೆ ಭ್ರಮತಾಂ ಯತ್ರ ಅಕಾರಣ ಕುಪಿತ ದ್ವಿತ್ರಾ ಫಲಾನ ದೃಶ್ಯಂತೆ. अपि च तत् मैत्रीम् उद्दिश्य एकम् सम्मिक्तं काव्यं जम्मिक्तं वसनदेशकालं मे आलिह्य भित्तिवा उल्लम्बन परमुहं धायि इति। तत् मित्रं कर्तव्यं यत् मित्रं व्यसनदेशकालं मे। स एव सखा यः व्यसने सखा। सम्प्रति तु सर्वेपि सखाय एव भवन्ति खलु। कीदृशः सखः एषः? आलिखितभित्ति पुत्रिका इव न पराङ्मुखो भवति। नाम यदि वयं भित्तौ किमपि मनुष्याकारं किमपि लिखामः, तत्तु पराङ्मुखत्वं न भजते कदाचित् खलु। वयं तु पराङ्मुखाः भवितुं शक्नुमः, परन्तु तत्तु सर्वदा सम्मुखः एव भवति। मित्रेणापि तथा भवितव्यम् इति कथ्यते। अपि च चन्द्रमुद्दिश्य एकम् ज्वह्नाजलेन चन्दो धुवैकलङ्कं दिशावहु मुहाणं न धुवै नियतलङ्कं सव्वो मुज्झै सकज्जेषु। ज्योत्स्नाजलेन चन्द्रः धावति कलङ्कं दिशावधु मुहाणां। चन्द्रस्तु श्रियैः शुभैः किरणैः सर्वासामपि दिग्वधूनां मुखानि शुभ्रीकरोति। परन्तु एवं कुर्वन्नपि स्वं कलङ्कमेव सः शुक्लीकर्तुं न शक्नोति। एवं तु बहुधा भवति एव। वयम् अन्यान् उपदेष्टुं शक्नुमः, तेषां दोषान् निवारयितुमपि शक्नुमः, परन्तु आत्मीयानेव दोषान् वयं निवारयितुं न शक्नुमः इति एतत्। एवम् इदानीं चरमः सङ्ग्रहः गाथारत्नकोशः इति, गाहारयणकोशो। एषः सङ्ग्रहः मया इदानीं सम्पाद्यते, अनूद्यते च। एतत् पुरा एव अस्य प्रकाशितं, परन्तु तत्र दोषाः सन्ति। पुनश्च पाठोऽपि न व्यवस्थितः, अतः अत्र परिष्कारं कृत्वा छायां लिखित्वा अनुवादं कृत्वा तत् कार्यम् इदानीं प्रचलति, मया क्रियते। मम मित्रं कश्चन
प्रतीक् इति सः गोटिङ्गन् इति विश्वविद्यालये स्थितः, तेन सह एतत् कार्यं प्रवर्तते। तस्मात् कानिचन पद्यानि उदाहरामि। गुणवन्ति एव अस्मिन् स्थितानि सर्वाणि अपि पद्यानि। कसिनं का ऊणमुहं पच्छादत्तं मुहेन होऊण दिन्नं फलं पलासेन तंपि सौनेः परिचित्तम्। ಈ ಪಲಾಶ ವೃಕ್ಷ ಮುಖ ಕೆಂಪು ಮಾಡಿಕೊಂಡು, ಮೊದಲು ಮುಖ ಕಪ್ಪು ಮಾಡಿಕೊಂಡು, ಆಮೇಲೆ ಮುಖ ಕೆಂಪು ಮಾಡಿಕೊಂಡು, ಆಮೇಲೆ ಕಷ್ಟಪಟ್ಬಿಟ್ಟು ಹೇಗೋ ಒಂದಿಷ್ಟೋ ಅಷ್ಟೋ ಹಣ್ಣುಗಳನ್ನು ಕೊಡ್ತಂತೆ. ಆಮೇಲೆ ಹಕ್ಕಿಗಳು ಅದು ನಮಗೆ ಬೇಡಪ್ಪ ಅಂತ ಅದನ್ನು ಬಿಟ್ಬಿಟ್ಟೋದ್ರಂತೆ. ಅಂದರೆ ಕೃಪಣಾನಾಂ ವೃದ್ಧಿ ಕೀದೃಶಿ ಭವತಿ ಇತಿ ಮುಖಂ ಕೃಷ್ಣೀಕೃತ್ಯ ಮುಖಂ ರಕ್ತೀಕೃತ್ಯ ತದನन्तरं किञ्चिदेव दास्यन्ति, अर्थिनस्तु एतत् किं न मे अपेक्षितम् इति तदपि विसृज्य गच्छन्ति कृपणस्य निन्दा। एतद् अत्र उद्दण्डसमासः दृश्यते अस्मिन् पद्ये। लच्छी करकमल वियास रेणुपूरिज्यमाण नलिनेहिं दीसन्ति ने अरोरा पुरहोविष्या धनञ्जयिं। लक्ष्मी करकमल विकास रेणुपूर्यमाण नयनैः दृश्यन्ते नैव रोरा पुरहोविष्या धनाढ्यैः। दृश्यन्ते नैव रोरा, रोरा नाम रोरो नाम दरिद्रः इति प्राकृते देशीशब्दः। प्राकृते बहवः देशीशब्दाः भवन्ति, तत् साक्षात् संस्कृतस्य एव अवतारः इति न, केवलं वर्णानां विपरिणामेन एव प्राकृतं भवति इति न, तत्र विशेषता वर्तते यथा मया उक्तं, तदपि इदानीम् उच्यते। कश्चन एव समयो विशिष्टः। प्राकृतस्य कश्चन स्वीया विशिष्टा शैली वर्तते। सर्वोऽपि संस्कृतज्ञः केवलं वर्णविपरिणामं ज्ञात्वा प्राकृतज्ञः भवति इति न, तत्र विशिष्टः परिश्रमः दातव्यः। तत्र तु देशीशब्देषु यथा रोरो नाम दरिद्रः इति, अथवा मडप्फरो नाम दर्पः इति, तथा बहवः भवन्ति। एवं हेमचन्द्राचार्येण देशीनाममाला इति कश्चन कोशः कृतः, यत्र देशीशब्दाः बहवः तत्र सङ्कलिताः। परन्तु अपरेपि सन्ति, तस्यापि कोशः करणीयः वर्तते। यत्सत्यं प्राकृतस्य कोशः एव न वर्तते, कश्चन सन्ति, परन्तु लघूनि एव। पाय्यशब्दमहण्णौ, प्राकृतशब्दमहारणमः इति कश्चन वर्तते, परन्तु वाङ्मयं बृहत् कोशस्तु लघुरेव। तस्मात् तदपि कार्यमेव। पूर्वं कदाचित् यदा अहं बोरि गतः, भण्डार्कर् इन्स्टिट्यूट् पुणे मध्ये, तत्र प्राकृतकोशनिर्माणस्य कार्यं प्रचलति बहुभ्यः वर्षेभ्यः, परन्तु न पुरतः गच्छति एव, तत्रैव तत् स्थगितः। एवं तत्र गतेन मया तत्रस्थः बाहुल्कर् महोदयः पृष्टः, आनररी सेक्रेटरी वर्तते, सः मया पृष्टः कथं प्रचलति कार्यं प्राकृतकोशस्य कार्यमिति। तदा सः आशु एव एकं पद्यं उक्तवान्, यत् पद्यं तु अहं न स्मरामि, परन्तु एषः भावार्थः तत् पद्यं विद्यते खलु। अद्भुतः कोऽपि कोशोऽयं विद्यते भवभारती, ययतो वृद्धिमायाति क्षयमायाति सञ्चयाति। तदेव सः किञ्चित् परिवर्तयित्वा अद्भुतः कोऽपि कोशोऽयं विद्यते तव भारती। कः कोशः? एषः प्राकृतकोश एव, यत्तैः निर्मीयते सकोशः। कल्पान्तमपि आगच्छतु, एषः कोशः किं समाप्तिं न गच्छति इति तेन उक्तं। क्वचित् समाप्तिं गच्छति, परन्तु न जाने भवति वा इति। एवं गाहारेण कोशे अन्यत् पद्यं। वङ्कभणियानि कत्तो धच्चि पेच्चियव्वाहिं ऊससियम्पि मुनिजै छैल्लजनसङ्कुले ग्रामे इति। छेकाः छैल्लाः इति उच्यते। संस्कृतेपि छेकशब्दस्तु वर्तते, प्राकृते एव प्राचुर्येण दृश्यते। छेको नाम विदग्धः, नाम विदग्धो नाम शास्त्रे वा काव्ये वा विदग्धः इति न। छेको नाम शृङ्गारे विदग्धः, पुनः स्ट्रीट् स्मार्ट् इति यत् कथ्यते, सर्वं तत् सः जानाति लोके किं प्रचलति इति, तादृशः छेकः इति। पदस्य बहवः अर्थाः सन्ति, भवतु। अत्र छेकस्य वर्णनं क्रियते। वङ्कभणियानि कत्तो अधच्चि पेच्चियव्वायि। वक्रभणितानि कतः? अहं कमपि पुरुषम्, इष्टं पुरुषं मार्गे गच्छन्तम् अहं कटाक्षयितुं न शक्नोमि, यतोहि एषः छेको जनः जानाति एव, ओ एवं जातवती इति। पुनः अधच्चि पेच्चियव्वाणि, अथवा एवं अहं साक्षात् द्रष्टुं न शक्नोमि, परन्तु एवं अर्धेनैव चक्षुषा किं द्रष्टुं शक्नोमि, केवलं तदपि न शक्नोमि, तदपि छेकजनाः जानन्ति एव। ऊचसियम्पि मुनिजै छैल्लजनसङ्कुले ग्रामे। ऊससियं नाम उच्छ्वसितं,
उच्छ्वसितमपि यदि अहम् उच्छ्वसामि अपि चेकजनाः जानन्ति अत्र तु किमपि शृङ्गारं न भवितुमर्हति ग्रामे इति चेकान् कश्चन वा निन्दति। एवम् अन्यत् सहसत्ति जम्नदित्थो सरहसचित्तेन जम्न आलत्तो उवआरो जम्नकओ तंच्यकलियं छैल्लेहिम्। सहसत्ति एषा प्रायेण एषा कापि नवयौवने स्थिता स्त्री गृहे एव तिष्ठति। कश्चन पुरुषः आगतः, तस्याः इष्टः, परन्तु सा तं न पश्यति। किमर्थम्? एते छेकाः सन्ति खलु। यदि पश्यामि ते जानन्ति अहम् एनम् इच्छामि इति, अथ न पश्यति। सहतीति यत् न दृष्टः, स न दृष्टः। सरहसचित्तेन जम्न आलप्तः, सरभसचित्तेन न सम्भाषितोऽपि सः। सम्भाषणमपि न करोमि, चेत् करोमि ते जानन्ति एव। प्रायेण मुखे हासः उद्भिद्यते, एवं ते तु जानन्ति चेकाः विदग्धाः। नाहं कथयामि, किमपि न भाषे। उवआरो जम्न कृतौ, उपचारोऽपि न कृतः। अहं फलादीनि अपि तं गत्वा न दास्यामि, जलादिकमपि न दास्यामि, ते जानन्ति। परन्तु तंच्यकलितं चैल्ले, भवतु तद्दृष्ट्वा एषः किमपि न करोति इति तद्दृष्ट्वा एव छेकाः जानन्ति इति। नाम नेगेटिव् एविडेन्स् इति यत् कथ्यते खलु, पासिटिव् एविडेन्स् इति भवति, किमपि दृष्ट्वा तेन तत् प्रमाणं भवति। परन्तु नेगेटिव् एविडेन्स् इत्यपि भवति, कस्यचित् अभावः एव कदाचित् प्रमाणं भवितुमर्हति। तेन नेगेटिव् एविडेन्स् द्वारा जानन्ति छेकाः इति। एतत् कदाचित् मया किमपि गणकयन्त्रे पश्यता एतत् ज्ञातं यत् समस्ते रामायणे तर्हि इति शब्दः न भवति। एतत्तु आश्चर्यकरं, समस्ते रामायणे तर्हि शब्दः न भवति। महाभारतेपि केवलं द्विवारमेव दृश्यते तर्हि शब्दः। कथम् एतत्? वयं तु सर्वदा के शब्दाः प्रयुज्यन्ते इति पश्यामः ग्रन्थेषु, परन्तु केन दृश्यन्ते इति तु न ज्ञायते। तस्मादपि प्रायेण कोऽपि तज्ज्ञानेनापि लाभो भवतु। अपि च प्रहेलिकापरम्परा प्राकृते वर्तते। किं वैशिष्ट्यं कस्य? तर्हि शब्दस्य किं वैशिष्ट्यं? नाम तर्हि शब्दस्तु सामान्यतया प्रयुज्यते एव खलु। कुत्र शब्दः न लभ्यते, कुत्र शब्दः अपि, कुत्र शब्दः तत्तु व्याकरण इति नास्ति। सुन्दरकाण्डे कश्चन श्लोकः अस्ति, यदि राक्षसराजानं न द्रक्ष्यामि, यदि सीतां कृतश्रमः न द्रक्ष्यामि, हत्वा राक्षसराजानम् आनयिष्यामि रावणम् इति हनुमान् कथयति। तदा आदौ यदि शब्दः प्रयुक्तः, यदि शब्दः प्रयुक्तः चेत् तर्हि शब्दः स्वयमेव स्थितः इत्यर्थः। तत्तु साधु एव, तत् प्रयोक्तव्य इति तु नास्ति, परन्तु तर्हि शब्दस्तु प्रसिद्धः शब्दः। अपि च रामायणं महाभारतं च बृहद्वर्तते, तत्र कति न सन्ति शब्दाः। तस्मिन् तर्हि शब्दः नागतश्चेत्, परन्तु तत्र अपशब्दत्वं नास्ति। अपशब्दत्वं नास्ति। कुत्र शब्दस्य अपशब्दत्वं, कुत्र इति शब्दस्य अपशब्दत्वम् अस्ति। कालिदासग्रन्थेषु न कोऽपि तत्र कुत्र शब्दः, कुत्र शब्दस्य अपशब्दत्वम् अस्ति। कुत्र शब्दस्य अपशब्दत्वं कालिदासः मन्यते इति विवादो नास्ति। कालिदासः कुत्र शब्दस्य अपशब्दत्वं मन्यते इति अत्र विवादः नास्ति। पुनः प्रहेलिकापरम्परा दरीदृश्यते प्राकृते। एताः प्रहेलिका तत्तु प्राकृते तु हियाली इति कथ्यते, हृदयवती इति छाया दीयते, हियाली इति। ते तु सर्वथा दुर्बोधाः एव प्रहेलिकाः। अहम् इदानीं द्वे उद्धरामि। जासा सहीः भणिया तुज्झमुखं पूर्णचन्द्र सारिथ्यं ताकीस मुद्धडमुहि करेण गण्डद्धलं कुसैः। काचित् स्त्री सखीभिः उक्ता, किमुक्ता? तव मुखं पूर्णचन्द्र सदृशम् इति। तत्सममेव स मुखेन हस्तेन मुखं स्पृशति। किमर्थम् इति प्रहेलिका। एतत्तु प्रायेण सर्वैरपि अनुमीयते, यतोहि मुखस्तु चन्द्रस्तु सकलङ्कः। यदि तस्याः मुखं
औपम्यं वदति तत्र कश्चन कलङ्कः किमपि तत्र स्थितम् इति अतः तत् निवारयितुं स्पृशति इति एतत्तु अनुमातुं शक्यते परन्तु इदानीं यदुच्यते तस्तु व्याख्यानं विना न ज्ञायते एव हन्तूणवरगयन्दं वाहो वाहाण मज्ज आरण्यि धुवैसरं पियैजलं तं जानः केन कज्जेन दिष्ट्या एतत् पद्यं वज्रालघ्ये अपि वर्तते तस्मात् तत्र व्याख्यां दृष्ट्वा मया अर्थो ज्ञातः अन्यथा तु न ज्ञायते कश्चन व्याधः गजेन्द्रं हत्वा हतवान् तदनन्तरं तमेव बाणं स्वीकृत्य जले प्रक्षाल्य तं जलं पिबति किमर्थम् इति व्याख्याता वदति यत् अपरे अपि तत्र व्याधाः तत्रैव स्थिताः सन्ति तदपि उक्तं तद् एवं तत्र कारणम् एतत् यत् सः एतत् दर्शयितुम् इच्छति यत् गजो स्वशक्त्या हतः न तु विषस्य शक्त्या इति अतः बाणो न विषसक्तः इति दर्शयितुं जलेन प्रक्षाल्य तं जलं पिबति इति तत्र परिहारः व्याख्याता दत्तम् एवं तत्र गाथा यत् अस्मिन् कोशे यत् मया इदानीं परिष्क्रियते तत्र एतादृशाः बहवः प्रहेलिकाः सन्ति तेषाम् अर्थस्तु दुर्बोध एव न ज्ञायते व्याख्या अपि न वर्तते तत् कथञ्चित् चिन्तनीयं कथं तत् परिह्रियते इति भवतु अस्य एव केषुचित् मासेभ्यः पूर्वम् अस्य अनुवादः आगतः हिन्दीभाषायां परन्तु तस्तु सर्वथा विवेकहीनमेव तत्र अनुवादकैः परिश्रमः न कृतः इति भाति तैः तेषां श्लेषाः न गोचरीभूताः पुनः बहवः दोषाः कृताः एवं न साधु कप्पणाभ्युदयस्य कृते वदतु कप्पणाभ्युदयः चमत्कारः एतत् कृष्णप्रसादाय कदाचित् मया उक्तम् एतत् कप्पिनाभ्युदयम् इति यत् काव्यं वर्तते कश्मीरात् आगतं तत्र कश्चन चमत्कारो वर्तते एतदपि परम्परातः लुप्ता एव एषः विषयः यत् तत्र कश्चन सर्गो वर्तते यत्र राजा एतत् बौद्धं काव्यं तत्र राजा बुद्धस्य स्तुतिं करोति कया भाषया करोति संस्कृतेन बुद्धस्य स्तुतिं करोति अपि च बुद्धः प्राकृतेन उत्तरं ददाति परन्तु एकस्मिन्नेव सर्गे भवति भाषाश्लिष्टः सर्गः अतः तस्मिन् सर्गे स्थिताः सर्वेपि सर्वाणि पद्यानि भाषाश्लिष्टानि नाम तत्पद्यं संस्कृतेनापि अवगन्तुं शक्यते प्राकृतेनापि अवगन्तुं शक्यते सवङ्गश्लेष भाषाद्वयाविष्टसवङ्गश्लेष मणिप्रवाळः तमिळ् मिक्स् नाम एतत् यथा तमिळ् मिक्स्ड् संस्कृत इस् मणिप्रवाळ मध्ये तमिळ् पदानि तावत् पदानां मिश्रणमेव भवति अत्र श्लेषः एव भवति नाम अत एव भाषाद्वयसमाविष्टः सभङ्गश्लेषः इति वक्तव्यम् तथा वक्तुं शक्यते एवं परन्तु एतत्तु मैकल् हान् इति कश्चन पुनः जर्मनी देशे एव स्थितो विद्वान् तेनैव एतत् निश्चितं परन्तु दुर्बोधः एव न अवगम्यते एव किं भवति इति तत्र विद्वद्भिर्कथञ्चित् मतिः प्रसारणीया तस्य अवगमने एवं गाथारत्नकोशः प्रायेण समाप्तमेव भाषणम् अन्ते अन्यदेकः कश्चन कोशः वैरोचनस्य रसिकप्रकाशनं रसियप आसन इति वर्तते एतत्तु न मुद्रितं न प्रकाशितं मातृका एव लभ्यते तत् एशियाटिक् सोसैटी आफ् बेङ्गाल् तस्मिन् मम समीपे मातृकायाः कापि वर्तते अहं क्रमेण तस्य सम्पादनं करोमि तस्मात् तस्याः मातृकायाः पद्यमेकमेव उद्धरामि अहम् एतत्तु उत्कृष्टः कश्चन कोशः तत्र प्राकृते चित्रकाव्यानि अपि सन्ति दुर्बोधानि परन्तु प्रायेण अवगम्यन्ते कालेन एकमेव पद्यम् उद्धरामि तस्मात् सीईय अग्गपश्चिमभागम् अनुहरहि दुर्जनो सुअणो छिद्दं गुणेहि एको पूरयीरो गुणेहि गुणवन्तो इति सूच्याः अग्रपश्चिमभागम् अनुहरति दुर्जनः सुजनः कविर्वदति दुर्जनः
सूच्याः अग्रभाग एव भवति, अपि च सज्जनः पश्चिमभाग एव भवति। कथम् एवं दुर्जनः छिद्रं करोति, यथा सूच्याः अग्रभागः छिद्रं करोति, नाम दोषैकदृक् पुरोभागिपदं गच्छति तथा छिद्रं करोति, तथा दोषमात्रं पश्यति दुर्जनः। अपि च सज्जनः पश्चिमभागवत् भवति, नाम पूरयति इतरः गुणैः गुणवान्। यथा सूच्याः अपरस्मिन् भागे गुणः नीयते, नाम थ्रेडिङ्ग् कुर्मः खलु, अतः तत्र गुणसम्बन्धः, तस्मात् सज्जनः तद्भाग एव इति वदति। एवं बहूनि पद्यानि भवन्ति, प्रायेण इदानीं मया समाप्यते, परन्तु ततः पूर्वम् अहं किञ्चित् वक्तुम् इच्छामि यत् केवलम् अत्र आगम्य एकेन करणेन श्रुत्वा अन्येन करणेन विसर्जनं तथा मा भूत् इति। यतोहि एषा परम्परा तु प्राकृतपरम्परा तु अद्य तस्य नामापि न श्रूयते। केचन अत्र तत्र एव कुर्वन्ति प्राकृतस्य अध्ययनम्। अतः कार्यं तु बहु अस्ति कर्तुं, नाम ग्रन्थानाम् अनुवादः इत्यादि, तदस्माभिः करणीयम्, अन्यथा तु लुप्तप्रायं लुप्यते एव इति एवम् उक्त्वा अहम् अत्र विरमामि। धन्यवादः।